सौधन्वनार्भवो मापभूत अस्मिन् हि वस्वने रत्नधे जङ्गमन्त्रिन्द्रमनुवो मदासः आगन्नृगोनामिह रत्नधे जमभूत् सोमस्य सुषूदस्य प्रीतिः सुकृत्य याजस्वपस्यया चेकम् विचक्रचमसम् च दुर्धा व्याघ्रोदचमसम् च दुर्धा सखेऽपि शिक्षेत्यब्रवीत अथैतवाजा अमृतस्य पन्थाम् गृहम् देवानामृभवस्वहस्ताः किम् मयस्विच्चमस एष आसयम् काव्येन चतुरो विचक्र अथासुनध्वंसवनम् मदाय पातर्भवो मधुनः सोम्यस्य सत्याकर्तपितरायुमाना सत्याकर्तचमसम् देवपानम् सत्या हरिधनुतरावतष्टेन्द्रवाहाभवो वाजरत्नाः गोपस्नोत्यभिवित्वे अह्नाम् तीव्रम् वाजसवनम्मदाय तस्मैरजिवृभवः सर्ववीरमाचक्षतवृषमो मन्दसानाः प्रातः सुतमविवोहर्यस्वमाध्यम् दिनम् सवनम् केवलम् ते स मृगभिः पिबस्वरत्रधेभिः सखीन्द्रचगृहे सुकृत्या ये देवासो अभवता सुकृत्या सेना जिवेदधिविनिषेद ते रत्नम् धातसपसो न पादः सौधन्वना अभवता मृता सह यत्तृतीयम् समानम् रत्नधेयमकृणुध्वम् सुपस्यासुहस्ताः तद्रिर्भवः परिषिक्तम् वजेदत्संवदेभिरिन्द्रियेभिः पिबध्वम् अनश्नो जातो अनभिसुरुक्त्यो रथस्त्रिचक्रः परिवर्तते रजाः महत्तद्वो देव्यस्य प्रवाचनम् यामृभवः पृथिवीम् यच्च पुष्यत रथये चक्रः सुहृदम् सुचेतसो विह्वलम् तम् मनसस्परिध्यया ताम् भून्वास्य समानस्य पीतया वो वाजार्भवो वेदयामसि तद्वो वाजार्भवः सुप्रवाचनम् देवेषु विद्भो अभवन्महेश्वरम् दिव्येयत्सन्ता पितरा सनाजुरा पुनर्जुमाना च रथा यतक्षत एकम् विचक्रचमसम् चतुर्वजम् निश्चर्म नो कामरिणीतधीतिभिः अथा देवेष्वमृतत्वमानस सृष्टिवाजार्भवस्तद्वमुख्यम् ऋतो रजप्रथमश्रवस्तमो वाजश्रुता सोऽयमदीजनन्नराः विद्वदष्टो विदधेषु प्रवाच्योऽयम् देवासोऽवधासविचर्षणिः स वाज्यर्वासर्षिर्वचस्य जासशूरो अस्तावृतनासु दुष्टराः स राजस्पोषम् स सुवीर्यम् दधेयम् वाजो विभ्वाम् गृभवोजमावीषु श्रेष्ठम् वह्मेशो अधीदायिदर्शतम् स्तोमो वाजार्भवस्तम् जूजुष्टन धीरासो हिष्ठकवयो विपश्चितस्तान्वजेना ब्रह्मणा वेदयामसि यूयमस्मभ्यम् धिषणाभ्यस्वरि विद्वांसो विश्वानर्यानि भोजना युमन्तम् वाजम् मृष सुष्ममुत्तममानो रजिमृभवस्तक्षतावजाः इह प्रजामिह रयिम् नराणायिह श्रवो वीरवत्तक्षतानः येन वयम् चितजेवाच्यन्यान्तम् वाजम् चित्रविभवो ददानः उपनो वाजा अध्वरविभुक्षा देवा जातपतिभिर्देवजानैः यथा यज्ञम् मनुषो भिक्ष्वा आसुदधिध्वेरन्
सुदिनेष्वन्नाम् देवो हृदे मनसे सन्तु यज्ञायुष्टासो अद्य हृदयम् निरोगुः प्रवस्सुतासो हरयन्त पूर्णाः क्रत्वे दक्षाय हर्षयन्त पीताः श्रीनायम् देवहीतम् यथा वस्तोमो बाजारभक्षणो ददेवाः जुह्वेमनुष्मदुपरासु भिक्षु जुष्मे स चा बृहद्दीवेषु सोमम् अस्मासुजद्रथायि भूतायस्य प्रावादिनस्तु निष्काः इन्द्रस्य सूनासवसो न पातो नो वश्चेत्यग्रियम् मदाय ऋभुभृभुक्षणो रयिम् वाजे वाजिन्तमञ्जुजम् इन्द्रस्वन्द्रम् हवामहे सदा सातमभस्विनम् सेदृभवोजमवथ यूयमिन्द्रश्च मत्यम् स धीभिरस्तु सनीता मेधसा तासो अर्वता विनो वाचारुभुक्षणः पतश्चेदनजष्टवे अस्मभ्यम् सूरयस्तुता विश्वासास्तरीषणि तन्नो वाजारुभुक्षणेन्द्रणा सत्यानयम् समस्वम् चर्षणेभ्यः पुरुषस्तमघत्तये उतो इमाम् दात्रा सन्धि पूर्वाजा पूर्वभ्यस्त्रसदस्यम् निदोषे क्षेत्रासाम् ददतुर्वरासाम् घनन्दस्युभ्यो अभिभूतिमुग्रम् उत वाजिनम् पुरुनिषिद्ध्वानन्दधिक्रामोदर्विश्वकृष्ट्यम् दिव्यम् सेनम् प्रोषितप्सु मासुम् सकृत्य मर्यो नृपतिनसूरम् यम् सेवनः प्रपदे भद्रवन्तम् विश्वः पूर्वदिहर्षमाणः पद्भिर्गृध्यन्तम् मेधयम् न सूरम् रथकुलम् वातमि भद्रजन्तम् यस्मारुन्धानो गध्या समत्सु सनूतरश्चरति गोषु गच्छन् आविर्वेजीगो विदधा निजिक्यतिरो रतिम् वर्याप आयोः उदस्मैनम् वस्रमधिन्नताजुमनुक्रोधम् दीक्षितयो भरेषु नीचायमानम् च सूरिन्नस्येनम् स्वसुमच्छयूथम् उदस्मात् प्रथमः स ऋष्यन्निवे वेदिश्रेणीभिरधानाम् सजम् कृण्वानो जन्यो न सुध्वारेणम् रेरीहत्किरणम् ददस्वान् उदस्य वाजी सहूरिर्वृदा वासुश्रूषमाणस्तन्वासुमर्ये तुरम् यजेषु तुरजन् ऋजव्योधिब्रवोः कीरते रेणुवृञ्जन् उदस्मास्यतम् यतो रीभद्योर्वृघायतो अभिजो भयन्ते यदा सहस्रमभिषीपयोधि दुर्वत्त्वस्मा भवति भीमरिञ्जन् उदस्मास्य पनयन्ति जनाः ज्योतिम् कृष्टिप्रो अभिभूतिमासोः उदैनमावः समिते भियन्तः परादधिक्रासरत्सहस्रैः आदधिक्रासमासा पञ्च गृष्टीः सूर्य इव ज्योतिषापस्तदान सहस्रसा स दशा भाज्यर्वाः पृणक्तु मध्वासमिमावचांसि आसुन्दधिक्रान्तमनुष्टवामदिवस्पृथिव्या उत च किराम उच्यन्तीर्मामुषसः सूदयन्त्वति विश्वानि दुरितानि वर्षन् महश्चर्कर्मर्वकृतप्रादधिक्राम्नः पुरुवारस्य विष्णाः यम् पूरुभ्यो दीदिमाम् सन्नाग्निम् ददधर्मित्रावरुणा ततूरिम् यो अश्वस्य दधिक्राम्नो अकारीत् समिद्धे अग्ना उषसो व्यूष्टौ अनागसन्तमदीति कृणो दशमित्रेण वरुणेन सजोषाः ऋषभूर्जो महोजतमन्मयि मरुतान् नाम भद्रम्
स्वस्तये वरुणम् मित्रमग्निम् हवामह इन्द्रम् वज्रबाहुम् इन्द्रमिवे जुभजे विह्वयन्त उदीरा न यज्ञमूपप्रयन्ताः दधिक्रामसूदनम् मत्याय दधुर्मित्रा वरुणानो अश्वम् दधिक्राम्नो अकारिणम् जिष्णोरश्वस्य बालिनाः सुरभिनो मुखाकरप्रणायुंषिदारिषत् दधिक्राव्नयिदनुशक्तिरा भविष्वालिन्मामृषसूदयन्तु अपामग्ने ऋषसूर्यस्य बृहस्पतेराङ्गिरसस्य जिष्णोः सत्त्वाभरिषोदभिषोदो वन्यसच्छ्रवस्यादिषवृषसुरन्यसत् सत्यो द्रवोद्रवरः परङ्गरोदधिक्रामेषमोजम् स्वर्जनत् उदस्मास्य द्रवदस्तुरन्यतः पर्णन्नवेरनुपादिप्रगर्धिनाः श्येनस्येवध्रजतो अङ्गम् परीदधिक्राम्नः सहोज्जातरित्रतः उतस्य वाजी क्षिपणिन्दूरण्यति ग्रीवायाम् बद्धो अभिकक्ष आसनि कदम् दधिक्रा अनु सन्तवी त्वत्पथामङ्गाम् स्यन्वापनी भणत् हंसूजिषद्वसूरन्तरिक्षसद्धोता वे जिषदतिर्दुरो नसत् नृषद्वसृदसद्यो मसदज्जा गोजादृतजा अद्रिजादृतम् इन्द्राको वाम् वरुणा सुम्नमापस्तोमो हविष्माम् अमृतो न होता यो वाम् हृदिः कदूमाम् अस्मदुक्तः पस्पर्शदिन्द्रावरुणा नमस्वान् इन्द्राहयो वरुणा चक्र आपी देवो मत्यः सख्याय प्रयस्वान् सहन्ति वृत्रा समिधेषु शत्रूनवोभिर्वा महद्भिः स प्रसृन्वे इन्द्राहरत्रम् वरुणाधेष्ठेच्छानृभ्यः स समानेभ्यस्ता यदि सखाय सख्याय सोमै सुतेभिः स्वप्रयसा मातरीते इन्द्राजुवम् वरुणादिज्यमस्मिन्नो जिष्ठमुग्रानिव जिष्ठम् वज्रम् यो नो दुरेवो मृगदर्दभीतिस्तस्मिन्निमाथामभिभूत्योजाः इन्द्रायुवम् वरुणा भूतमस्याधियः प्रेतारा वृषभेव धेनोः सा नो दुहीयज्ञव सेव गत्वीसहस्रधारापया सा मही गौः लोके हितेतराय पुर्वरा सुशीके वृषरश्च पुंसे इन्द्रानो अत्र वरुणास्यातामवोधस्मापरीतज्ञायाम् युवामिध्यवसे पूर्व्याय परिप्रभूति गभीषस्वापि ीमहे सख्याय प्रियाय सूरामम् हृष्ठा पितरेव शम्भु तावाम् धियोप सेवा जगन्ती राजन्न जग्मुर्यभयोः सूदाहु श्रियेण गावसोमस्तुरिन्द्रम् गिरो वरुणम् मे मनीषाः इमायिन्द्रम् वरुणम् मे मनीषाग्मन्नुभद्रवीणमिच्छमानाः उपेवस्तुर्ज्योष्टारजिपवस्वो रघ्वीरिवश्रवसो भिक्षमाणाः अश्वस्य आत्मनारथ्यस्य पुष्टेर्नित्यस्य राजः पताय स्याम ताचक्राराहूतजनव्यसीभिरस्मत्क्रारायो नियुतः सजन्ताम् आनो बृहन्ता बृहतीभिरूती इन्द्रजातम् वरुणवाजसातौ यद्यज्यमः प्रदनासु प्रक्रीडान्तस्य वाम् श्यामसनितार आजेः मम द्विता राष्ट्राम् क्षत्रियस्य विश्वायोर्विश्वे अमृताधिधानः कृतम् सजम् देवरुणस्य देवाराजामि कृष्टे रूपमस्य वव्रेः अहम् राजा वरुणो मह्यन्तान्य सूर्याणि प्रथमाधारयन्त
कृतम् सचम् देवरूणस्य देवाराजानि कृष्णे रूपमस्य भव्रेः अहमिन्द्रो वरूणश्चेम यज्ञोर्वीगभीरेण च शीसुमेके त्वष्टे भविष्वाभुवनानि विद्वान्समैरजम् रोदसीधारयम् च अहमपोऽभिन्वमुक्षमानाधारयन्ति वंसदनृतस्य ऋतेन पुत्रो अदितेर्धृतभूतत्रिधातु प्रथयद्विभूम मान्नरस्वस्वाजयम् तो माम् मृता समरणे हमन्ते कृणोम् न्याजम् मघवाघमेन्द्रयम्भूत्योजाः अहन्ता विश्वाचकरम् नगरम् मादेव्यम् सहो वरते अप्रदीतम् यन्मासो मासो ममदन्यदुःखोभे भजेते रजसी अपारे विदुष्टे विश्वाभुवनानि कस्यता प्रब्रवीषिवरूणाय वेध त्वम् वृत्राणि सन्विषेज घन्वान् त्वम् वृताङ्गारिणायिन्द्रसिन्धून् अस्माकमत्र पितरस्तासन् सप्तर्षयो दौर्गहे बध्यमाने तराजन्द्रत्र सदस्यमस्यायिन्द्रन्न वृत्रतुरमर्धदेवम् पुरुकुत्सानीहि मामदा सद्धव्येभिरिन्द्रावर्णानमोभिः अथा राजानन्द्र सदस्यमस्या वृत्रहणम् ददसुरर्धदेवम् राजा वयम् स समाम् सोमदेम हव्येन देवाहवसेन गावाः ताम् धेनुमिन्द्रावरुणायुमन्नो विश्वाहा धत्तमनपस्फुरन्तीम् कपुस्रवक्रतमो यज्ञियानाम् भन्दारो देवः क्रतमो जुषाते कस्येमाम् देवी ममृतेषु प्रेष्ठाम् हृदि श्रेष्ठामसुष्टुतिम् सुहव्याम् को मृलादिकतम आगमिष्टो देवानामुकतमः सम्भविष्टः रथम् कमाहुर्द्रवदस्वमासंयम् सूर्यस्य दुहिता वृणीत भक्षोहिष्मागच्छ दैवतोद्योनिन्द्रो न शक्तिम् परितज्ञायाम् इवाजाता दिव्यासु पन्नाकया सचीनाम् भवतः सचिष्ठा कामाम् भूतुमादिष्कया नास्वीनागमथो हूयमाना को वाम् महश्चिद्यजसो अभीकपुरुष्यतम् माध्वीनस्रानभूति उरुहाम् रथः परिरक्षतिज्ञामायत्स मुद्रादभिवर्तते वाम् मध्वामाध्वीमधूवाम् मृषायन् यत्स्रीम् वाम् वृक्षो धुरजम् भक्वाः सिन्धुर्गवाम् रसया सिञ्जरस्वाम् घृणामयो रुषासः परिग्मन् तदूर्वामजिरम् चेति यानम् येन पति भवतः सूर्यायाः ेहयद्वाम् समनापवृक्षे सेयमस्मे सुमतिर्वाजरत्ना वृष्यदम् जरिदारम् युवम् हस्कामो नासत्यायुभद्रिक् तम् वाम् रथम् भयमद्याहूवेम पृथुजयमश्विना सङ्गदिङ्गोः यः सूर्याम् वहति बन्धुराजर्गिर्वाहसम् पुरुतमम् वसूयुम् युवाम् सृजमश्विना देवताताम् दिवो न पातावनधस्सजीभिः युवोर्वपुरभिवृक्षः सृजम् देवहम् जियत्कगुहासो रथेवाम् को वा मद्याकारते रातहम् व्यपूतये वासुतपेयाय वार्कैः ऋतस्य वा वर्षे पूर्व्याय नमो ये मानो अश्विनावर्तत् हिरण्ययेन पुरुभूरथे नेमम् यज्ञम् ना सत्योपजातम् इवाथयिन्मधूनः सोम्यस्य दधतो रत्नम् विधते जनाय
आनो जातम् दिवो अच्छा पृथिव्या हिरण्येन सुवृता रथेन मा वा मन्ये निजमन्दे वयम् तस्मै यद्धरेणाभिः पूर्व्या वा नूनो दयम् पूर्वीरम् मृगन्तम् दस्रामि माथामुभयेष्वस्मे नरो यद्वामश्विना स्तोममामन् सधस्तूतिमाजमीरासो अग्मन् इहेद्वाहम् समनापवृक्षे चेजमस्मे सुमतिर्वाजरत्ना उदृष्यतम् जरितारम् यमम् वश्रितः कामो ना सत्यायुभद्रिग् एतस्य भानुयत्रियुज्यते रथम् परिज्मा दिवो अस्य सानवि वृक्षासोऽस्मिन् मिथुना अधितृजो धृतिस्तुरीजो मधुनो विरप्सते उद्वाम् वृक्षासो मधुमन्तजीरथे रथा अश्वासभुषसो व्यूष्टिषु अपोर्नुबन्धस्तमापरीवृतम् स्वा अन्नशुक्रम् तन्वन्तारजाः मध्वपिबतम् मधुते वीरासवीरुतप्रियम् मधूने युञ्जाथाम्रथम् आवर्तनिम् मधूना जिन्वधस्पथो धृतिम् वहेथे मधुमन्तमश्विना हंसा सोजे वाम् मधुमन्तो अश्रुधो हिरण्यवर्णा बुहुवाषद्बुधाः उदप्रतो मन्दिनो मन्दिनिस्पृशो मध्वो न वक्षस्वनानि गच्छतः स्वध्वरा सो मधुमन्तो अग्नय उस्राचरन्ते प्रतिवस्तो रश्विना यन्निक्तहस्तस्तरणिर्विचक्षणसोमम् सुरावमधुमन्तमद्रीभिः आके निपासो अहभिर्दविद्वधस्वा अर्णशुक्रम् तन्वन्तारजाः सूरश्चिदस्वान्यजानयीयते विश्वाङ्गनुस्वधया चेतथस्वथः रवामवोचमश्विनाधियन्धारथस्वस्वो अनरोजो अस्ति येन सद्यः परिरजांसि जातो हविष्मन्तम् धरणिम् भोजमच्छ अग्रम् पिबा मधूनाम् सुतम् वा योजविष्टिषु त्वम् हि पूर्वपासि शरेणानो अभिष्टेभिर्नियत्वा इन्द्रसारथिः वायो सुतस्य द्रम्पतम् आवाम् सहस्रम् हर जगिन्द्र वायु अभिप्रयाः वहन्तु सोमपीतये रथम् हिरण्यबन्धुरमिन्द्रवायुस्वध्वरम् आयिच्छातो दिविस्पृशम् रथेन पृथुपाजसादास्वाम् सर्वगच्छतम् इन्द्रवायु इहागतम् इन्द्रवायु अयम् सुतस्तम् देवेभिः सजोषसा विपदम् दासुषो गृहे इह प्रजानमस्तु वामिन्द्रवायोऽभिमोचनम् इह वाम् सोमपीतये वायो शुक्रो आयामि ते मध्वो अग्रन्थिविष्टिषु आयाहि सोमपीतये स्वार्घो देवलियुत्वता इन्द्रश्च वायवेषाम् सोमानाम् पीतिमर्हतः युवामिहियन्तीन्द्रवो निर्नमापो न सध्यग् वायविन्द्रश्च सुष्मिना सरथम् सवसस्पति निजित्वम् तानभूतजायातम् सोमपीतये या वाम् सन्ति पुरस्पृहो नियुतो धासुषे नरा अस्मेताजिज्ञवाहसेन्द्रवायु नियच्छतम् विहिहोत्रा अवीता विपो नरायो अर्यः वाजवा चन्द्रेण रथेन याहि सुतस्य पीतये निर्युवानो असस्तीर्नियुक्त्वा इन्द्रसारथिः वाजवा चन्द्रेण रथेन याहि सुतस्य पीतये अनु कृष्णे वसुधिति ये माते विश्वपे सुधा वाजवा चन्द्रेण रथेन याहि सुतस्य पीतये
महम् कृत्वा मनोयुजो युक्तासो नवतिर्नव वायमा चन्द्रेण रथेन जाहि सुतस्य पीतये वायो शतम् हरीणाम् विवस्वपोष्याणाम् उदवाते सहस्रिणो रथायातुपाजसा इदम् वा भास्ये हविः प्रियमिन्द्रा बृहस्पति उक्थम् मदश्च सस्यते अयम् वाम् परिषिच्यते सोमा इन्द्रा बृहस्पति चारुर्मदाय पीतये आना इन्द्रा बृहस्पति इहमिन्द्रश्च गच्छतम् सोमपा सोम पीतये अस्मे इन्द्रा बृहस्पति गृन्धत्तम् सदग्निम् अश्वावन्तम् सहस्रिणम् इन्द्रा बृहस्पतिः वयम् सुते गीर्भिर्भवामहे अस्य सोमस्य पीतये सोमामिन्द्रा बृहस्पतिर्गतम् दाशुषो गृहे मादये धाम् तदोकसा यस्तस्तम् भसः सा विज्ञो अन्ताम् बृहस्पतिस्त्रिषधस्तोरवेण तम् रत्ना सर्षयोधीध्यानाः पुरो विप्रादधे मन्द्रजिह्वम् धुनेत यः सुप्रकेतम् मदम् तो बृहस्पते अभियेनस्तदस्रे बृहन्तम् शिवप्रमलब्धपूर्वम् बृहस्पते रक्षतादस्य योनिम् बृहस्पते यापरमापरापदतातरितस्पृशोनिषेदुः तुभ्यम् खादावता अद्रिदुग्धामध्वश्चोदन्त्यभिरो विरत्सम् बृहस्पतिः प्रथमम् जायमानो महो ज्योतिषः परमे व्योमन् सप्तास्यस्तु विजातो रवेणमि सप्तरश्मिरथमस्तमांसि सदृष्टुभासर्क्वता गणेन बलम् रुरोचफलिकम् रवेण बृहस्पतिरुसृया हव्यसूदः कलिक्रदद्वावसतीरुदायत् एवा पित्रे विश्वदेवाजवृष्णे यज्ञैर्वीधेमनमसा हविर्भिः बृहस्पते सुप्रजा वीरवन्तो वयम् स्यामपदयोरजीणाम् स यद्राजा प्रतिगण्यानि विश्वा सुष्मेण तस्थाभिवीर्येण बृहस्पतिम् यः सुभृतम् विहति वल्भूयति वन्दते पूर्वभागम् स यक्षे विशुधितवोकसि स्मे तस्मायिला बिन्वते विश्वदानी तस्मै विशस्वयमेवानमन्ते यस्मिन् ब्रह्माराजनि पूर्वजेति अप्रतीतो जयति सन्धराणि प्रतिजनन्यान्युदयासरन्या अवस्य वेजो वरीवक्रणोति ब्रह्मणे राजातमवन्ति देवाः इन्द्रश्च सोमम् विवरम् बृहस्पतेऽस्मिन् यज्ञे मन्दसानावृषण्वसु आवाम् विशन्त्विन्दवस्वाभुगोऽस्मेरयम् सर्ववीरम् नियच्छरम् बृहस्पत इन्द्रवर्धरम् नः सजासावाम् सुमतिर्भूत्वस्मे अभिष्टम् धियो जिगृतम् पुरम् धीर्जस्तमर्यो वनुषामरातीः भद्रन्नो अपि वातयमनाः ओ हरिः ओ इदमुत्यत्पूरुतमम् पुरस्ताज्योतिस्तमसोमयुनावदस्तात् नूनम् दिवो दुहितरो विभाजीर्गानुषसोगराय अस्तूरुचित्रामृतः पुरस्तान्विताजीव स्वरवोद्धरेषु यो गृहस्य तमसोद्वारोच्छन्दीरभ्राञ्चुतयः पावकाः ीरजलीरयन्तभोगान् राधो देहा जोषसो मघोनीः
अजित्रे अन्नपणयस्य सन्तबुध्यमानास्तमसो विमध्ये सनजो नमो भाजामो बभूजाजूषसो वो अद्य येनानवग्वे अङ्गीरे दशग्वे सप्तास्येरेवतीरेव दूष यूयम् हि देवीर्वृतयुग्भिरस्वैः परिप्रजाथ भुवनानि सद्यः प्रबोधयन्तीरुषसन्नम् जीवाच्चतुष्पाच्चरथाय जीवम् स्मिदासाम् कथमा पुराणीयया विधानाभिधुर्भूणा सुमयच्छभ्रावृषदशरणम् जनविज्ञायन्ते सदृशीरदुर्जाः साधाता भद्रावृषदः पुरासूरभिष्टिज्युम्नादृतजातसत्याः श्रीजानस्य समानमुक्थैस्तुमञ्चम् सङ्ग्रवीणम् सद्याप ताचरन्ति समना पुरस्तात् समानतः समनापप्रधानाः ऋतस्य देवीः स्वबुधानागवान्नसर्गा पुषसो जनन्ते तालिन्वे एव स मनास मानीलनीतवन्नाघुषसश्चरन्ति ऊहन्तीरभ्रमसि तमृषद्भिः शुक्रास्तरोभिश्रुतयोरुचाराः त्रयीन्द्रिबोधितरोऽपि भातेर्प्रजावन्तम् यच्छतास्मासु देवीः श्योनादावः प्रतिबुध्यमानाः सुदीर्घस्य पतयस्याम तद्वो दिवोदितरो विभातिरुपब्रुवंषसो यज्ञकेतुः वयम् स्यामयशसो जनेषु तद्यौश्च धत्ताम् पृथिवी च देवी प्रतिष्यासूनरीजनीम् युच्छन्ति परिश्वसु दिवो दर्शितुहिता अश्वेव चित्रारुषी मातागवामृतापरी सखा भूदश्विनोः रुषाः उदसखास्यश्विनोः ऋतमाता गवामसि ऋतौषोपस्वयीशिषे याभयद्वेषसन्त्वातिकित्सूनृतावरि प्रतिस्तोमैरभुस्महि प्रतिभद्राद्रक्षतगवां सर्गानरस्मजाः पोषा प्रापुरुद्रयाः आपपृषे विभावरिव्या वज्योतिषातमाः पुषो अनुस्वधामाव आद्यान्तनोषिरश्मिभिरान्तरिक्षमुरुप्रियम् पुषः शुक्रेण ज्योतिषाः तद्देवस्य स पितुर्वार्यम् महद्वृणीमहे असूरस्य प्रचेतसः छद्दर्येण दासुषे यच्छदित्मना तन्नो महामुदयान् देवो अत्युभिः दिवो धर्ता भुवनस्य प्रजापतिः पिशङ्गम् द्रापिम् प्रति मुञ्चते कविः विचक्षणः प्रतयन्नापृणन्नुर्वजीनरत्सवितासुम्नमुख्यम् प्रारजांसि दिव्यानि पार्थिवाश्लोकम् देवः कृणुते स्वायधर्मणे प्रबाहु अस्रात्सविता सवीमनि निवेशयन् प्रसुवन्नक्तुभिर्जगत् अदाभ्यो भुवनानि प्रजाकसद्व्रतानि देवः सविताभिरक्षते ्राग्बाहूभुवनस्य प्रजाभ्यो धृतम् व्रतो महो अध्वस्य राजति क्षम् सवितामहि त्वरात्रीरांसि परिभूस्त्रीणि रोचना तिस्रो दिवः पृथिवीस्तिस्रयन्वदिस्त्रभिर्वृतैरभिनो रक्षदित्मना बृहत्सम् न प्रसभीता निवेश नो जगतस्थातुर्भयश्चयो वशी स नो देवस्य विदासम् न यच्छत्वस्मेक्षयाय त्रिवरूथमम् हसः आगन् देव ऋतुभिर्वर्ध दुःक्षयम् दधातु नः स विदासु प्रजामिषम्
सराहक्षराभिरहभिश्चजिन्वतु प्रजावन्तम् रजिमस्मे समिन्वतु अभूर्देवस्य पितावञ्जोनुनयिदानीमह्न उपवाच्योनृभिः ज्योरत्नाभजिमानवेभ्य श्रेष्ठम् नो अत्र द्रवीणम् यथा दधत् देवेभ्यो हि प्रथमम् यज्ञेभ्यो मृधत्वम् सुवसि भागमुत्तमम् आदिद्यामानम् सवितर्व्यो नृजेनो चीनाजीर्भितामानुषेभ्यः अचित्तीयच्च ग्रमादैव्येजने दीनैर्दक्षैः प्रभूतिपूरुषत्वता देवेषु च सवितर्मानुषेषु दत्त्वम् नो अत्र सुभतादनागसः न क्रमिये सवितुर्दैव्यस्य तद्यथा विश्वम् भुवनम् धारयिष्यति यत्पृथिव्यामरिमन्नास्वम् गुरिर्वश्मन् दिवः सुमति सत्यमस्य तत् इन्द्रज्येष्ठान् बृहद्भ्यः पर्वतेभ्यः क्षयाङ्गेभ्यः सुमसि पस्यावतः यथा यथा पतयन्तो विये विरजेमैव तस्थः सवितः समायते एते त्रिगहन् सवितः समासो दिवे दिवे सौभगमासुमन्ति इन्द्रोद्या वा पृथिवी सिन्धुरद्भिरादित्यैर्नो अदितिः शर्मायम् सत् कोपस्त्रातापसवः कोपरूताद्या वा भूमि अदिते त्रासीचान्नः सहीयसो वर्णवेत्रवर्थात् कोपो ध्वरेवरीबोधादिदेवाः प्रजेधामानि पूर्व्याण्यर्चान्वियदुच्चान्वियोतारो अमूराः विधातारो विदेतधुरजस्रारुतधीतयोरुचन्दधस्माः प्रपस्या आमदीतिम् सिन्धुमर्कैः स्वस्तिमीरे सख्याय देवीम् उभेयथा नो अहनि निपातपुषासा नक्ताः करतामलब्धे व्यर्यमावरुणश्चेतिमन्था विषस्पतिः सुजितम् गातुमग्निः इन्द्रा विष्णो नृवधृढस्तवा नाशर्म नो यन्तमम भद्वरूथम् आपर्वतस्य मरुतामपांसि देवस्य त्रातुरवृभगस्य ्यादुतनपुरुष्येत् नूरोदसी अहीना बुद्ध्येनस्तु वेदरेभिरप्येभिरिष्टैः समुद्रम् न सञ्चरणे सनिष्यवो घर्मस्वरसो नद्यो अपव्रन् देवैर्नो देव्यदीर्निपातु देवस्त्रागतामप्रयच्छन् न हि मित्रस्य मरुणस्य धासिमर्हामसि प्रमियंसान् भग्नेः अग्निरेशेव सव्यस्याग्निर्महसौभगस्य तान्यस्मभ्यम् रासते उषो मघोन्यवहसूते मार्या पुरु अस्मभ्यम् वाजिनी व्रजि तत्सुनस्य विदा भगो वरुणो मित्रो अर्यमा इन्द्रो नो राधसागमत् महीद्या वा पृथिवी जिहज्येष्ठे रुचा भवताम् सुजयद्भिरर्कैः यत्सीम् वरिष्ठे बृहदेवीमिन्वन् बृहद्धोक्षापप्रधानेभिरेवैः देवी देवेभिर्यजते यदत्रैरमीनदीकस्थवृक्षमाणे ऋतारीयसदृहा देवपुत्रे यज्ञस्य नेत्री सृजयद्भिरर्कैः स यत् स वा भुवनेष्वासयजिमेद्या वा पृथिवी जजान उर्वीगभीरेदयसी सुमेके अवंसे धीरः सच्चासमीरत् नूरोदसी बृहद्धम्
नोपरूथैः पत्नीमद्भिर्षयन्ति सजोषाः पुरुषे विश्वे यजते निपातम् धियास्याः वरथ्यस्य दासाः प्रभाम् महिद्यवे अभ्युपस्तुतिम् भरामहे शुचिरुपप्रशस्तये पुनाने तन्वामिथस्वेन दक्षेण राजतः ऊह्याधे सनाधृतम् महि मित्रस्य साधतस्तरम् दीविप्रतीहृतम् परियज्ञम् निषेदतुः क्षेत्रस्य पतिना वयम् हितेने व्रजयामसि गामस्वम् पोषयित्वा सनो मृळादीदृशे क्षेत्रस्य पते मधुमन्दमूर्तिम् धेनुरीपयो अस्मासु धुक्ष्व मधुश्रुतम् घृतमेव सुपूतमृतस्य नः पतयो मृळयन्तु मधुमतीरोषधीर्यावहापो मधुमन्नो भवत्वन्तरिक्षम् क्षेत्रस्य पतिर्मधुमान्नो अस्पृश्यन्तो अन्वेन चरेण सुनम् वाः सुनम् नरः सुनम् क्लेशतुलाङ्गलम् सुनम् वरत्राबध्यन्ताम् सुनमष्टामुदिङ्गय सुनासीराम् वाचम् यद्दिविचक्रसुःपयाः येने मामुपासिञ्चतम् अर्वाची सुभगे भवसि देवन्दामहे त्वा यथा नः सुभगासि यथा नः सुफलासि इन्द्रस्यीताम् निगृह्णादुताम् पूषाणो यच्छतु सा नः पयस्वती दुहामुत्तरामुत्तराम् समाम् सुनम् नः पाला विग्रेषन्तु भूमिम् सुनम् कीलासा अभियन्तु बाहैः सुनम् वर्जन्यो मधूनापयोभिः सुनाधीरा सुनमस्मासु धत्ताम्।